हाँ, मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। गतदिने अस्माभिः अषष्ठ्यर्थ बहुव्रीहौ नामार्थयोरभेद संसर्ग एव इति व्युत्पत्तेः व्यभिचारः अस्ति न वा इति विषयः अवगतः। तत्र विपेक्षावादी अस्याः व्युत्पत्तेः अषष्ठ्यर्थ बहुव्रीहौ व्यभिचारं प्रदर्शयति। तत्समाधाने एकार्थी भाववादी वैयाकरणः वदति समासे वृत्तौ अस्माभिः एकार्थी भावः अंगीक्रियते, अर्थात समुदाये एका शक्तिः एका च उपस्थितिः तत्र एक एव पदार्थः तत्र परस्परम् अन्वयः एव नास्ति इति कृत्वा व्यभिचारः वक्तुं न शक्यते। कुतः व्युत्पत्तेः व्यभिचारः तत्रैव भवितुमर्हति यत्र व्युत्पत्तेः विषयः। व्युत्पत्तिस्तावत् विभिन्नौ उपस्थिति विषया, समासे तावत् एको उपस्थितिः तत्र भिन्ना भिन्ना पदार्थो उपस्थितिरेव नास्ति इति कृत्वा तत्र व्युत्पत्तेः विषयता नास्ति। अतः यत्र व्युत्पत्तेः विषयत्वं नास्ति तत्र व्युत्पत्तेः व्यभिचारः वक्तुं न शक्यते इति समाधानम् एकार्थी भाववादिना दत्तमासीत्। तदुपरि पुनः विपेक्षावादी वदति, भो विपेक्षावादेपि विपेक्षावादः इत्यस्य अयम् अभिप्रायः यथा वाक्ये विपेक्षा पृथक् पृथक् पदार्थानाम् उपस्थितिः तदनन्तरं पदार्थयोः सम्बन्धः, तद्वत् समासेपि विपेक्षारूपं सामर्थ्यम् आदाय वृत्तिः समासः अंगीक्रियते। एवञ्च समासेपि पृथक् पदार्थो उपस्थितिः अनन्तरं पदार्थयोः सम्बन्धः इति विपेक्षावादः। एकार्थी भाववादे तु तत्र पृथक् पृथक् उपस्थितिः समासे नास्ति, एका एव विशिष्टा उपस्थितिः, अतः तत्र अन्वयस्य चिन्ता एव नास्ति, व्युत्पत्तेः विषयता नास्ति, अतः व्युत्पत्तेः तत्र व्यभिचारः वक्तुं न शक्यते। तदुपरि पुनः विपेक्षावादी वदति, भो प्राप्तोदकः इत्यत्र विपेक्षावादः एव अंगीक्रियताम्, विपेक्षारूपं सामर्थ्यम् अंगीक्रियताम्, तदापि व्यभिचारः नास्ति। भवता यया रीत्या व्यभिचारः दत्तः सा रीतिः इदानीं नैव अंगीक्रियते। कथं तत्र व्यभिचारः, केवलं संस्मारयामि एकवारं। तत्र अस्माभिः विपेक्षावादे प्रोक्तं प्राप्तोदकः इत्यत्र उदक इति प्रातिपदिकेन उदकस्य उपस्थितिः, प्राप्त प्रातिपदिकेन प्राप्त रूप प्रातिपदिकेन प्राप्तिरूपायाः क्रियायाः उपस्थितिः। एवञ्च एकस्य नामार्थस्य उदकस्य द्वितीये प्राप्तिरूपे नामार्थे कर्तृक्रियाभाव संबंधेन अन्वयः अथवा स्वनिष्ठ कर्तृता निरूपकत्व संबंधेन अन्वयः, अयञ्च संबंधः भेद संबंधः। तथा भेद संबंधांगीकारे व्युत्पत्तेः व्यभिचारः। पुनः प्राप्ति पदार्थस्य कर्मत्व संबंधेन ग्रामादौ अन्वयः, एवञ्च उदक कर्तृक प्राप्ति कर्म ग्रामः इति शाब्दबोधः जायते। प्राप्तोदक इति पदेन तु उदक कर्तृक प्राप्ति कर्मेति बोधः। एवञ्च द्वयोः नामार्थयोः अत्र बहुव्रीहौ स्वनिष्ठ कर्तृता निरूपकत्वरूप भेद संबंधेन अन्वयात् भवति व्युत्पत्तेः व्यभिचारः इति पूर्वपक्षः। समाधानं तु एकार्थी भावम् अंगीकृत्य वैयाकरणैः दत्तम्। पुनरपि अत्र आशंकते विपेक्षावादी, विपेक्षावादेपि अत्र व्युत्पत्तेः व्यभिचारः नास्ति। कथं नास्ति, का सा रीतिः इदानीं वर्णयितुं सप्रभवति। तस्य अयम् अभिप्रायः वस्तुतः वैयाकरणानाम् एष सिद्धान्तः।
पाचकः देवदत्तः कर्तृप्रत्ययस्थले कृतप्रत्ययस्थले कृदन्तस्थले अस्माभिः प्रत्यार्थस्य प्राधान्यम अंगीक्रियते। कृदन्तस्थले तद्धितान्तस्थले वा सर्वत्र प्रत्यार्थस्य प्राधान्यम प्रकृत्यर्थस्य धात्वर्थस्य तत्र विशेषणत्वम अंगीक्रियते। यथा पाचकः इत्यत्र पच धातुः अक प्रत्ययः। पच धातुः विक्लित्यनुकूल व्यापारम अर्थम ब्रूते। अक प्रत्ययः कर्तरि संजातः। अतः प्राचाम वैयाकरणानां यत्र कर्तरि कर्मणि अधिकरणे वा प्रत्ययः भवति तस्य प्रत्ययस्य आश्रयः अर्थः। अतः कर्तृरूपे अर्थे संवृत्तः यः अक प्रत्ययः तस्य आश्रयो अर्थः। तत्र च प्रकृत्यर्थ प्रत्यार्थयोर्मध्ये प्रत्ययार्थस्य प्राधान्यम अंगीकृत्य पाचकः इत्यस्य विक्लित्यनुकूल व्यापाराश्रयः इत्यर्थः। पुनः पाचक पदार्थस्य विक्लित्यनुकूल व्यापाराश्रयस्य अभेद संबंधेन देवदत्त पदार्थे अन्वयः। एवंच विक्लित्यनुकूल व्यापाराश्रया भिन्नः देवदत्तः अत्र बोधः जायते। एवमेव तद्धितस्थलेपि उपगोर अपत्यम औपगवः इत्यत्रापि तत्र अण प्रत्ययस्य यः अपत्य रूपः अर्थः तस्य प्राधान्यम्। एवंच उपगू संबंधी अपत्य पदार्थः अपत्यम इति बोधः औपगव प्रातिपदिकात् जायते। अर्थात् अत्रापि तद्धित प्रत्यार्थस्य अपत्यस्य प्रकृत्यर्थापेक्षया प्राधान्यम विशेष्यत्वम अस्माभिः अंगीक्रियते। किंतु पचति इत्यादि स्थले तिगंत स्थले भाव प्रधानम आख्यातम सत्व प्रधानानि नामानि इत्यादि वचन प्रामाण्यात् अस्माभिः प्रकृति प्रत्ययौ सहार्थम ब्रूतस् तयोस् प्रत्यार्थस्य प्राधान्यम अयम नियमः नांगीक्रियते। अस्य अपवादभूतः अयम नियमः भाव प्रधानम आख्यातम्। अतः अनेन अपवादभूत नियमेन तिगंतस्थले अस्माभिः तत्र प्रत्यार्थस्य प्राधान्यम नांगीक्रियते अपितु प्रकृत्यर्थस्य धात्वर्थस्य क्रियायाः प्राधान्यम अंगीक्रियते। तत्र विवादः अस्ति, तत्र वयं न गच्छामः। तत्र प्राचां मते किंचित भिन्नता, नव्यानां मते किंचित भिन्नता, किंतु इदं साम्यं धात्वर्थस्य प्राधान्यम प्रत्यार्थस्य विशेषणत्वम्। तत्र धात्वर्थ पदेन क्वचित फलं गृह्यतां क्वचित व्यापारः इति नव्यमतम्। प्राचां मते तु कर्तृप्रत्ययस्थलं भवेत् कर्म प्रत्ययस्थलं वा भवेत् सर्वत्र धात्वर्थस्य व्यापारस्य प्राधान्यम अंगीक्रियते। एवंच पचत इति पदात् न्याय दृष्ट्या पचत इति वाक्यात् शाब्दबोधः भवति एक कर्तृवृत्ति वर्तमान कालिक विक्लित्यनुकूलः व्यापारः। अर्थात् अत्र धात्वर्थः विक्लित्यनुकूल व्यापारः प्रकृत्यर्थः तस्य प्राधान्यम प्रत्ययस्य अर्थः कर्ता कर्तुस्तावत् विशेषणत्वं प्रत्यार्थस्य अत्र विशेषणत्वम् अंगीक्रियते। एवंच किमागतम् कृत प्रत्ययस्थले कृदन्तस्थले सर्वत्र प्रत्यार्थस्य प्राधान्यम प्रकृत्यर्थस्य धात्वर्थस्य विशेषणत्वं तिगंतस्थले आख्यातस्थले विशेषवचनेन प्रत्यार्थस्य यत् प्राधान्यम तस्य प्राधान्यस्य त्यागः क्रियते। प्रकृत्यर्थस्य धात्वर्थस्य व्यापारस्य फलस्य वा प्राधान्यम वैयाकरणैः अंगीक्रियते। इयमत्र स्थितिः। किंतु व्यपेक्षावादी इदानीं वदति प्राप्त इति पदं
कृदन्तं पदमस्ति। अत्र प्राप्ति इति कृदन्त प्रातिपदिकम्। अत्र प्रत्यार्थस्य प्राधान्यं भवता अङ्गीक्रियते। अत्र प्रत्यार्थस्य प्राधान्येन भाव्यम्। एवं च प्राप्ति इति पदे प्रपूर्वकः आपधातुः, तस्य प्राप्तिः अर्थः। तप्रत्ययः इदानीं कर्तरि विहितः, अतः तप्रत्ययस्य कर्ता अर्थः। आहत्य यदि प्रत्यार्थस्य प्राधान्यम् अस्माभिः अङ्गीक्रियते तदा तु प्राप्ति इति पदस्य प्राप्तिकर्ता, यथा पाचकः इत्यत्र पाककर्ता इति बोधः, तद्वत् प्राप्ति इति पदेन प्राप्तेति प्रातिपदिकेन प्राप्तिकर्ता इति बोधः जायते। किन्तु नैयायिकैः विपेक्षावादिभिः इदानीं प्रोच्यते, अयि भो, त्वया प्रत्यार्थ प्राधान्यस्य त्यागः पचत् इत्यादौ कृतः वर्तते, अतः अत्रापि प्रत्यार्थ प्राधान्यस्य त्यागः क्रियताम्। तथा करणे अत्र व्यपेक्षावादेपि व्युत्पत्तेः व्यभिचारः नास्ति। किमर्थं भवता एकार्थी भावम् अङ्गीकृत्य तत्र व्यभिचारशङ्कावारणं कृतम् इति प्रश्नः। कथमिदानीं व्यपेक्षावादेपि तथा स्थिति। यदा अस्माभिः पचति इत्यत्र यथा प्रत्यार्थ प्राधान्यं त्यक्तं तद्वत् अत्रापि प्राप्त पदादि विषये यदि अस्माभिः प्रत्यार्थ प्राधान्यस्य त्यागः क्रियते तदा प्राप्ति इति पदस्य कः अर्थः? कथञ्च अत्र विपेक्षावादेपि अभेदा अन्वयः, तथा सति कथन्न व्यभिचारः इदानीं तृतीयं प्रतिपादनीयम्। तर्हि पचत् इति दृष्टान्तः वर्तते। अत्र प्रत्यार्थ प्राधान्यस्य त्यागः प्रकृत्यर्थस्य प्राधान्यम् अङ्गीकृतं। तद्वत् प्राप्तपद विषये यदि प्रत्यार्थस्य विशेषणत्वं प्रकृत्यर्थस्य प्राप्तिरूपायाः क्रियायाः प्राधान्यं यदा अङ्गीक्रियते तदा प्राप्त इति पदस्य, पश्यतु, पचति इत्यत्र ति प्रत्ययस्य कर्ता अर्थः। ति इत्यस्य त्रयः अर्थाः भवन्ति। तत्र ति इत्यस्य कर्तृरूपः अर्थः एकः, पुनः एकत्वं संख्या, पुनश्च वर्तमानकालः। पच धात्वर्थः विक्लित्तिः, तदनुकूलः व्यापारः। अन्वयः प्रकारः कथं भवति? ति प्रत्यार्थस्य एकत्वस्य कर्तृपदार्थे अन्वयः। कर्तुश्च वृत्तित्व संबंधेन व्यापारे अन्वयः भवति। विक्लित्ति रूपस्य फलस्य अनुकूलत्व संबंधेन व्यापारे अन्वयः। ति प्रत्यार्थस्य वर्तमान कालस्य वृत्तित्व संबंधेन व्यापारे अन्वयः, अथवा अवच्छेद्यावच्छेदक भाव संबंधेन व्यापारे अन्वयः। एवंच एकत्व विशिष्टः जः कर्ता तद्वृत्तिः विक्लित्तिजनकः वर्तमानकालिकः व्यापारः इति बोधः जायते। प्रकृतेऽपि किमस्ति? प्राप्ति इत्यत्र तप्रत्ययस्य कर्ता अर्थः। धातोः प्रकृतेः प्राप्तिः अर्थः। इदानीं तप्रत्यार्थस्य कर्तुः वृत्तित्व संबंधेन प्राप्तिक्रियायां प्रकृत्यर्थे विशेषणत्वम् अङ्गीक्रियते। एवंच प्राप्त इति प्रातिपदिकस्य प्राप्तेति नाम्नः इदानीम् अर्थः भवति कर्तृवृत्ति प्राप्ति। एवंच यदा एवम् अर्थः भवति तदा व्यभिचारः नास्ति। कुतः? इदानीम् अत्र पदद्वयम्, उदक इति प्रातिपदिकं, पुनश्च प्राप्त इति प्रातिपदिकम्। उदक पदस्य जः उदकार्थः तस्य इदानीं तत्र प्राप्ति इति पदस्य जो हि अर्थः कर्तृवृत्ति प्राप्ति रूपो अर्थः, तदैकदेशे कर्तरि इदानीम् उदक पदार्थस्य अभेदेन अन्वयः क्रियते। पुनः विशेष्य भूतायाः
प्राप्तिक्रियायाः कर्मत्वसम्बन्धेन ग्रामादौ अन्वयः क्रियते। एवञ्च प्राप्तोदकः इति पदात् व्यपेक्षावादे अयमिदानीं बोधः सम्पन्नः। कः बोधः? उदकाभिन्नः जः कर्ता तद्वृत्तिः या प्राप्ति तत्कर्म। ईदृशे बोधे स्वीक्रियमाणे तत्र एकस्य उदकरूपस्य नामार्थस्य द्वितीये प्राप्तरूपनामार्थैकदेशे नामार्थे कर्तरि तत्र अभेदेन अन्वयात् नामार्थयोर अभेद संसर्ग एव इति व्युत्पत्तेः अत्र व्यपेक्षावादेपि व्यभिचारः नास्ति। तर्हि किमर्थम् एकार्थी भावम् अङ्गीकृत्य व्यभिचारशङ्कायाः समाधानम्? एवञ्च इदम् आगतं पचति गच्छति पठति इत्यादिषु स्थलेषु यथा प्रत्यार्थ प्राधान्यं वैयाकरणैः त्यक्तं तदवत् प्राप्त पदादि विषयेपि यदि अस्माभिः तत्र सामान्य नियमेन प्राप्तस्य प्रत्यार्थ प्राधान्यस्य त्यागः क्रियते, प्रकृत्यर्थस्य प्राधान्यं विशेष्यत्वम् अंगीक्रियते, एवञ्च प्राप्तेति पदस्य कर्तृवृत्ति प्राप्तीत्यर्थः। तत्र एकदेशे कर्तरि उदक पदार्थस्य अभेदेन अन्वयः, पुनः प्राप्तिरूपायाः क्रियायाः कर्मत्व संबंधेन ग्रामादौ अन्वये प्राप्तोदकिति पदात् उदक कर्तृक प्राप्ति कर्मेति बोधांगीकारे नामार्थयोर अभेद संसर्ग एव इति व्युत्पत्तेः व्यपेक्षावादेपि व्यभिचारः नास्ति। तर्हि किमर्थम् अस्माभिः एकार्थी भावः अङ्गीकरणीयः इति तस्य शङ्का। तां शङ्काम् अग्रे समाधत्ते तत्र वैयाकरणः एकार्थी भाववादी वदति भो भवता अनया रीत्या यद्यपि तत्र व्युत्पत्ते व्यभिचारः वारितः किन्तु तद्वारणं युक्तं नास्ति। कुतः? अत्र एकस्तावत् न्यायः वर्तते नामार्थयोर अभेदेव संसर्गः। तत्र द्वितीयस्तावत् न्यायः वर्तते पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन। अतः यद्यपि अत्र एकं विषयम् अहम् उपस्थापयामि। किमस्ति? घटपदस्य यदा घटत्व विशिष्टे घटे शक्तिः तदा घटोपि घटपदवाच्यः घटत्वमपि घटपदवाच्यम् इत्यत्र संशयो नास्ति। घटपदवाच्यता यथा विशेष्ये प्रधाने तथैव प्रकारभूते विशेषणीभूते घटत्वेपि वाच्यता अस्ति इत्यत्र संशयो नास्ति। किन्तु पदार्थत्व व्यवहारस्तु घटे एव न तु घटत्वे। कुतः? पदार्थत्वम् अत्र पारिभाषिकं, न केवलं पदार्थत्वं नाम पदनिष्ठ शक्ति विषयत्वं पदार्थत्वम् इति न। यदि पदनिष्ठ शक्ति विषयत्वं पदार्थत्वम् इति पदार्थ लक्षणं स्यात् तदा तु यथा घटस्य घटपदनिष्ठ शक्ति विषयत्वं तथैव घटत्वस्यापि घटपदनिष्ठ शक्ति विषयत्वम् अस्ति। अतः उभयत्रापि पदार्थत्वं स्यात्। किन्तु शाब्दबोध प्रक्रियायाम् ईदृशं पदार्थत्वं नैव अङ्गीक्रियते। अत्र अन्वयबोध काले पदार्थत्वं नाम पदनिष्ठ शक्ति ज्ञानाधीनो उपस्थितीय मुख्य विशेष्यता आश्रयत्वं। सामान्य भाषया यदि ब्रूमः तर्हि पदजन्य प्रतीति विशेष्यत्वं पदार्थत्वम्, पदजन्य प्रतीति प्रकारत्वं पदार्थैकदेशत्वम्। अर्थात् पदश्रवणानन्तरं या खलु पदार्थोपस्थितिः तस्याम् उपस्थितौ यः अर्थः विशेष्यतया भासते सः पदार्थः, तस्याम् उपस्थितौ यस्तावत् अर्थः प्रकारतया भासते सः अर्थः पदार्थैकदेशः। यथा घटपदजन्या
या घटत्व विशिष्ट घटोपस्थिति तस्याम उपस्थितौ घट पदार्थः प्राधान्येन प्रतीयते विशेष्यतया प्रतीयते अतः घटः पदार्थः तस्याम उपस्थितौ विशेषणतया प्रकारतया प्रतीयमानं यद घटत्वं तद घटत्वं पदार्थैकदेशः न तु पदार्थः। अतः किं भवति पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इति कश्चन नियमः अस्माभिः कल्पितः। कथं कल्पितः? लौकिकः अयं न्यायः। यदि अयं न्यायः न स्यात् तदा बहूनि दूषणानि व्युत्पत्तिवादे दत्तानि। तत्टीकायां जया टीकायाम् अन्यासु टीकासु नैकानि दूषणानि दत्तानि सन्ति। काञ्चित् दूषणानि अत्र अस्माभिः प्रोच्यन्ते। पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इति नियमः यदि अस्माभिः नाङ्गीक्रियते तदा गौरनित्या अयं प्रयोगः स्यात्। अयं प्रयोगः न भवति। कुतः? गोपदार्थस्य अनित्यत्वात् गौः नित्या इति प्रयोगो न भवति। यदि पदार्थैकदेशेऽपि पदार्थस्य अन्वयः स्यात् तदा गौर्नित्या घटो नित्यः इत्यादयः प्रयोगाः स्युः। कुतः? इदानीं नित्यपदार्थस्य यद्यपि घटे अन्वयः बाधितः अभेदान्वयः बाधितः किन्तु गवी वर्तमानं यद् गोत्वं पदार्थैकदेशः गोत्वं तत्तु नित्यं। तत्र नित्यपदार्थस्य अभेदान्वयः संभवति। एवञ्च गौरनित्या इत्यत्र बोधः स्यात् नित्या भिन्नं यद् गोत्वं तद् विशिष्टा गौः। अस्मिन् बोधे कापि अनुपपत्तिर् नास्ति। तथैव घटो नित्यः इत्यत्रापि नित्या भिन्नं यद् घटत्वं तद् विशिष्टः घटः इत्याकारकः बोधः स्यात्। योग्यता तु वर्तते किन्तु अयं प्रयोगः नैव भवति। अयं प्रयोगः नैव करणीयः इति कृत्वा अस्माभिः पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इति न्यायः कल्पितः। कल्पिते च अस्मिन् न्याये इदानीं किं भवति? नित्यपदार्थस्य घटपदार्थे गोपदार्थे अभेदान्वयः बाधितः। घटत्वे गोत्वे च अन्वयः भवितुम् अर्हति किन्तु गोत्वं घटत्वं पदार्थैकदेशः अतः तत्र अन्वयो न भवति इति कृत्वा गौरनित्या घटः नित्यः इत्यादयः प्रयोगाः न भवन्ति। एतेषां प्रयोगाणां साधुत्ववारणाय अस्माभिः पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इति न्यायः कल्पनीयः। अत्र भैरवी टीकायाम् एकः अपरोपि प्रयोगः दत्तः। भवतां पार्श्वे या भैरवी टीका वर्तते तस्यां टीकायाम् अहं मन्ये भैरवी टीकायाम् एकः प्रयोगः दत्तः वर्तते। तत्र पाठः सम्यक् नास्ति इति भाति। तत्र परशुरपरशु इति लिखितं। यदि पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इति न्यायः नाङ्गीक्रियते तदा परशुरपशुः इति प्रयोगस्य आपत्तिः दत्ता वर्तते किन्तु तत्र पाठः सम्यक् नास्ति इति भाति। तत्र प्रयोगः भवेत् पशुरपशुः। अयं प्रयोगः न भवति। कथं न भवति? पशुः अपशुः अयं प्रयोगः नास्ति। यतः पशुः पशुभिन्नो न भवति इति कृत्वा पशुरपशुः इति प्रयोगो न जायते। यदि पदार्थैकदेशेऽपि पदार्थान्वयः अङ्गीक्रियते तदा अयमपि प्रयोगः स्यात्। कुतः? पशुपदार्थे यद्यपि पशुभेदः वक्तुं न शक्यते किन्तु पशुपदार्थैकदेशे पशुत्वे पशुभेदः वक्तुं शक्यते। एवञ्च पशुभिन्नं यत् पशुत्वं तद्विशिष्टः पशुः इत्यस्मिन् बोधतात्पर्ये अस्य प्रयोगस्य साधुता स्यात् किन्तु अयं प्रयोगः न भवति। तथैव घटः अघटः इति प्रयोगः न भवति। कुतः? घटे घटभेदः नास्ति किन्तु पदार्थैकदेशे यदि पदार्थान्वयः अङ्गीक्रियते तदा घटे घटभेदस्य असत्त्वेपि
घट पदार्थैक देशे घटत्वे घट भेदस्य अन्वय संभवेन घट भिन्नं यद घटत्वं तद विशिष्टो घटः इति बोधनाय घटो अघटः इत्यपि प्रयोगः स्यात्। इत्थं बहूनि दूषणानि तत्र तत्र ग्रन्थेषु दत्तानि सन्ति अस्य न्यायस्य अनङ्गीकारे। अतः एतेषां प्रयोगाणां साधुत्ववारणाय पदार्थः पदार्थेन अन्वेति न तु पदार्थैक देशेन इति न्यायः अस्माभिः अङ्गीकार्यः। यद्यपि अयं न्यायः लौकिकः तथापि शास्त्रे अस्य न्यायस्य स्वीकरणम् आवश्यकम्। इत्थं प्राप्तोदकः इत्यत्र व्यपेक्षावादिना कथं व्यभिचारः वारितः भो। इदानीम् उदक पदार्थस्य तत्र प्राप्त पदार्थैक देशे कर्तृरूपे अर्थे अभेदान्वयं संपाद्य व्युत्पत्ते व्यभिचारः वारितः, किन्तु पदार्थस्य पदार्थैक देशे अन्वयः एव न भवति। अतः पदार्थैक देशान्वयेन तत्र व्युत्पत्तेः व्यभिचारशङ्कावारणं न सम्भवति इति कृत्वा एकार्थीभावः अङ्गीकर्तव्यः एव। अतः इदानीं पदार्थः पदार्थेन अन्वेति न तु पदार्थैक देशेन इति न्यायसहितेन नामार्थयोर अभेदेव संसर्गः इत्यस्य न्यायस्य किं तात्पर्यम् अत्र अंशद्वयम् इदानीं भवति। यदि अयमपि न्यायः तत्र अनुस्यूतः तत्र आगतः तदा अस्मिन् न्याये अस्यां व्युत्पत्तौ अंशद्वयम्। कथम् अंशद्वयः? एकः अंशः किं भवति इदानीं? तत्र पूर्वं सामान्येन उक्तं नामार्थयोर अभेद संसर्ग एव, अत्र अंशद्वयं क्रियताम्। किं किं भवति इदानीं? नामजन्य प्रतीति विशेष्योरेव अन्वयः एकः अंशः। पूर्वं किं भवति? नामजन्य प्रतीति विशेष्योः पदार्थयोः परस्परम् अन्वयः, न तु नामजन्य प्रतीति विशेष्य प्रकारयोर परस्परम् अन्वयः। तत्र विशेष्य प्रकारयोः अन्वयः पूर्वं निषिध्यते। सच अन्वयः कथं भवति? सच अभेदेन, अर्थात नामजन्य प्रतीति विशेष्योरेव अन्वयः, न तु विशेष्य प्रकारयोः परस्परम् अन्वयः। सच अन्वयः अभेदेन। इदानीं भवता किं कृतं? नामजन्य प्रतीति विशेष्यः उदक पदार्थः, तस्य उदक पदार्थस्य यत्र भवता अन्वयः क्रियते स पदार्थः प्राप्तेति नामजन्य प्रतीति विशेष्यः पदार्थः नास्ति। तत्र कर्तृरूपः पदार्थः प्राप्त रूप नामजन्य प्रतीति प्रकारः न तु विशेष्यः। अन्वयस्तावत् कयोः? नामजन्य प्रतीति विशेष्योरेव अन्वयः। इदानीम् उदक पदार्थस्य पदार्थैक देशे अन्वयः एव नास्ति, तदा कुतः अभेदान्वयः? भवता किं क्रियते? उदक पदार्थस्य कर्तृरूपे पदार्थैक देशे अभेदान्वयः। अस्माकं नियमानुसारेण तत्र विशेष्य प्रकारयोः अन्वयः एव बाधितः, अन्वयः एव निषिद्धः, तर्हि अभेदान्वयः इति तु वक्तुमेव न शक्यते। यदि च नामजन्य प्रतीति विशेष्ययोः अत्र परस्परम् अन्वयः क्रियते तदा तु व्यभिचारः विपेक्षावादे अस्त्येव। कुतः? अत्र नामजन्य प्रतीति विशेष्यभूतः अर्थः उदक पदार्थः, पुनः प्राप्त रूप नामजन्य प्रतीति विशेष्य रूपः अर्थः तत्र कर्तृवृत्ति प्राप्ति, तस्यां प्राप्तौ क्रियायाम् उदक पदार्थस्य अभेदान्वयः न संभवति अयोग्यत्वात्। तत्र तु प्राप्ति क्रियायां तत्र वृत्तित्व संबंधेन कर्तृता संबंधेन वा अन्वयः कर्तुं शक्यते। सच अन्वयः भेदेव अन्वयः न तु अभेदान्वयः। इत्थञ्च व्यपेक्षावादे अत्र व्युत्पत्ते व्यभिचारः अस्त्येव। अतः व्युत्पत्तेः वदतु। किम्?
हाँ हाँ, तत्र तस्य न्यायस्यापि क्वचित् क्वचित् व्यभिचारः भवति। यथा संपन्नो व्रीहिः तस्य व्यभिचारः कथं नास्ति इति प्रश्नः। तदा व्युत्पत्तिवादेव इमे सर्वे विषयाः पाठ्यन्ते। किमस्ति तत्र यद्यद् पदार्थ पदार्थतावच्छेदकयोः, यद्यद् पदार्थ पदार्थतावच्छेदकयोः अन्वयबोधः प्रमाणिकः तदतिरिक्तः पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन। तत्र पदार्थतावच्छेदकं नाम पदार्थैकदेशः। यद्यपि क्वचित् क्वचित् पदार्थस्य पदार्थैकदेशेन साकम् अन्वयः भवति, किन्तु यः प्रामाणिकः अन्वयबोधः तत्रैव तथा अङ्गीक्रियते। अत्र तु एकार्थी भावस्वीकारेण यदि सर्वस्यापि निर्वाहः तर्हि एकदेशे अन्वयस्वीकरणं तु अनर्थकमेव। अवगतम्? हाँ, तत्रापि तत्र पदार्थैकदेशे वस्तुतः अन्वयः नास्ति। कथं नास्ति? अग्रेपि तत्र व्युत्पत्तिवादग्रन्थे विचारः अस्ति, सः तत्रैव विषयः अवगन्तव्यः। भवतां प्रश्नः सम्यक्। अत्र क्वचित् क्वचित् पदार्थस्य पदार्थैकदेशेनापि अन्वयः भवति। यथा वेदाः प्रमाणम् इत्यादिषु स्थलेषु तत्र सुपदार्थस्य एकत्वस्य प्रकृत्यर्थे प्रमाणे अन्वयः नास्ति, अपितु प्रकृत्यर्थतावच्छेदके प्रमितिकरणत्वे अन्वयः। तथैव संपन्नो व्रीहि इत्यत्र व्रीहि पदोत्तरा या सुविभक्तिः तदर्थस्य एकत्वस्य प्रकृत्यर्थे अन्वयो नास्ति, अपितु प्रकृत्यर्थतावच्छेदके व्रीहित्वे अन्वयः क्वचिद् अङ्गीक्रियते। पश्चात् तु वस्तुतः परम्परा सम्बन्धेन पदार्थेव अन्वयः इति कल्पना तत्र कृता वर्तते भवेन्नाम, किन्तु तत्रैव तादृशः अन्वयः अङ्गीक्रियते यत्र अन्वयबोधः प्रामाणिकः। अत्र तु पदार्थैकदेशेन साकं पदार्थस्य अन्वयबोधः नैव प्रामाणिकः इति कृत्वा अत्र तस्य न्यायस्य बाधः नैव अङ्गीक्रियते। अवगतम्? किन्तु अत्र केचन विषयाः प्रतिपादनीयाः। सामान्यतः अत्र भवद्भिः विषयः अवगतः। कः विषयः अस्ति? व्यपेक्षावादी वदति भवता प्रत्यार्थ प्राधान्यम अर्थात प्रत्यार्थ प्राधान्य त्यागः कृतः वर्तते पचति इत्यादौ, तथैव प्राप्त पदादि विषयेपि प्रत्यार्थ प्राधान्यस्य त्यागः क्रियताम्। अतः प्राप्तिति पदेन कर्तृवृत्ति प्राप्तिरिति बोधः। तदैकदेशे उदक पदार्थस्य अन्वयः क्रियताम् इति उक्तं तेन। अनन्तरम् अस्माभिः समाधानं दत्तं पदार्थः पदार्थेन अन्वेति इति न्यायसहकारम् आदाय नामार्थ्योर अभेदेव संसर्गः इत्यत्र अंशद्वयम्। प्रथमः अंशः नामजन्य प्रतीति विशेष्योरेव अन्वयः, न तु नामजन्य प्रतीति विशेष्य प्रकारयोः परस्परम् अन्वयः। अत्र तु विशेष्य प्रकारयोः अन्वयः क्रियते, स अन्वयः एव अप्रमाणिकः। यदि अन्वयः एव नास्ति तदा अभेदान्वयस्य का कथा? अभेदान्वयः भवितुं नार्हति। अतः या रीतिः व्यपेक्षावादिना प्रदत्ता सा रीति नैव ग्राह्या इति वैयाकरणैः प्रोक्तम्। किन्तु अत्र ग्रन्थविषये किञ्चिदहं वदामि। प्रायेण छात्राः किम् अनुभवन्ति? अत्र पूर्वपक्षी एवं वदति यथा पचति गच्छति पठति इत्यादिषु तिङन्तस्थलेषु सर्वत्र प्रत्यार्थ प्राधान्यस्य त्यागः क्रियते, तथैव प्राप्त पदादि विषये सर्वत्र प्रत्यार्थ प्राधान्यस्य त्यागः। यथा पाचकः देवदत्तः, प्राप्तः आनन्दः इति विग्रहवाक्येपि तथा कर्तुं शक्यते। इयमत्र स्थितिः नास्ति। भवन्तः सर्वेपि सूक्ष्मदृष्ट्या तत्रत्यां भैरवी टीकाम् अन्यञ्च ग्रन्थं पश्यन्तु। तद्ग्रन्थावलोकनेन तत्र रहस्यं किञ्चित् भाति। तत्र पूर्वपक्षिणः अयमभिप्रायः प्राप्त पदादि विषये सर्वत्र तथा करणीयमिति न, अपितु तस्य अयम् अभिप्रायः वर्तते यथा प्राप्तम् उदकं यम्
इति विग्रहवाक्यात् यदर्थकर्मक प्राप्तिकर्तृ अभिन्नम उदकम प्राप्तिकर्तृ उदकम अत्र उदकस्य प्राधान्यम। यदा वृत्तिः भवति तदा तु उदकस्य प्राधान्यम नास्ति, तदा तु उदककर्तृक प्राप्तिकर्मेति बोधः। अर्थात विग्रहवाक्ये उदकस्य प्राधान्यम, वृत्तौ तु उदकस्य विशेषणत्वम् इयं स्थितिः वर्तते। अर्थात विशेष विशेषण भाव व्यत्यासः वर्तते। एकत्र अन्यत्रापि भवतः अहं नयामि। यथा चित्रगुः इति प्रयोगः, चित्राः गावः यस्य इति विग्रहवाक्यात् यत् संबंधी चित्राभिन्नाः गावः इति बोधः, गो पदार्थस्य प्राधान्यम्। किन्तु चित्रगुः इति समासेन अन्य पदार्थस्य प्राधान्यम्, तत्र बोधः भवति चित्राभिन्न गो संबंधी स्वामी। एवंच वृत्ति विग्रहयोः विशेष विशेषण भाव व्यत्यासः प्राचीनैः वैयाकरणैः अंगीक्रियते। यद्यपि नागोजी भट्टेन वृत्ति विग्रहयोः सर्वथा समानार्थकत्वं विशेष विशेषण भाव व्यत्यासः नास्ति इति अग्रे वयं निरूपयिष्यामः। विशिष्य शेखर ग्रंथे अत्रापि अग्रे आगच्छति। किन्तु प्राचां मते तु तत्र वृत्ति विग्रहयोर्मध्ये विशेष विशेषण भाव व्यत्यासः दृश्यते। यथा दृश्यते तथैव इदानीं प्रत्यार्थ प्राधान्यस्य सर्वत्र त्यागः करणीयः इति न, अपितु वृत्ति महिम्ना प्राप्तम उदकम यम इति वाक्ये प्रत्यार्थ प्राधान्यमस्तु, तत्र त्यागो मास्तु, तत्र आवश्यकता नास्ति, किन्तु प्राप्तोदक वृत्ति विषये तथा कल्पनं करणीयम्। अयम अभिप्रायः टीकावलोकनेन भाति। आहत्य किमागतम्? पाचकः देवदत्तः, पाठकः देवदत्तः, गच्छन् देवदत्तः इत्यादिषु सर्वेषु वाक्येषु प्रत्यार्थ प्राधान्य त्यागः करणीयः इति नाभिप्रायः अत्र पूर्वपक्षिणः, अपितु प्राप्तोदकादि वृत्ति विषये वृत्ति महिम्ना विशेष विशेषण भाव वैपरीत्यं कल्पनीयम् इति पूर्वपक्षिणः आशयः। अतएव तत्र भैरवी टीकायां पचति इत्यत्र यथा प्रत्यार्थ प्राधान्यस्य त्यागः तदवत् वृत्ति विषये इति लिखितं, न तु विग्रह वाक्ये। अतः इदं न भ्रमितव्यं यत् पूर्वपक्षी इत्थं वदति यत् सर्वत्रैव विग्रहे वृत्तौ सर्वत्र दृष्टान्तम् आदाय प्रत्यार्थ प्राधान्यस्य त्यागः करणीयः इति शंकितुः न अभिप्रायः, अपितु यथा विशेष विशेषण भाव वैपरीत्येनापि वृत्ति अस्माभिः अंगीक्रियते वृत्ति महिम्ना, तदवत् पचत इत्यादि दृष्टान्तम् आदाय वृत्ति विषये प्रत्यार्थ प्राधान्यस्य त्यागः कर्तुं शक्यते इति तस्य अभिप्रायः। समाधानं भवद्भिः अवगतमेव। अतः एकवारं पूर्वं ग्रन्थम् अहं पठामि। अत्र एवञ्च प्राप्तोदकावित्यर्थः न च व्यपेक्षावादेपि प्राप्तपदादि विषये पचतीत्यादौ क्लृप्तत्यागस्य। अत्र क्लृप्तत्यागस्य इत्यत्र बहुव्रीहि समासः। क्लृप्तः सिद्धः त्यागः यस्य तत् क्लृप्तत्यागं प्रत्यार्थ प्राधान्यम्। अर्थात प्रत्यार्थस्य यत् प्राधान्यं तस्य प्राधान्यस्य त्यागः क्लृप्तः निश्चितः सिद्धः वर्तते क्व पचत इत्यादि तिगन्तस्थले। अतः क्लृप्त त्यागस्य इत्यत्र तु बहुव्रीहि समासः। क्लृप्तः सिद्धः त्यागः यस्य तत् क्लृप्त त्यागं किं प्रत्यार्थ प्राधान्यं तस्य यथा अस्माभिः पचत इत्यादौ क्रियते
अर्थात प्रत्यार्थ प्राधान्यस्य त्यागः क्रियते तदवदेव पचति इत्यादौ क्लिप्त त्यागस्य प्रत्यार्थ प्राधान्यस्य वृत्तौ त्यागेन पश्यतु। अत्रापि शब्दरत्न ग्रंथे हरिदीक्षितः अपि वदति सर्वत्र प्रत्यार्थ प्राधान्यस्य त्यागः इति न। हाँ, तर्हि अत्रापि शब्दरत्नकारः हरिदीक्षितः अपि वदति प्रत्यार्थ प्राधान्यस्य वृत्तौ त्यागेन न तु सर्वत्र वाक्ये प्रत्यार्थ प्राधान्यस्य त्यागः। वृत्तौ त्यागेन विशेषण विशेष भाव वैपरीत्यस्य सिद्धतया यदा वृत्तौ अस्माभिः प्रत्यार्थ प्राधान्यस्य त्यागः क्रियते तदा विशेष विशेषण भावस्य वैपरीत्यं जायते एवंच प्राप्तिकर्ता इति बोधः न भवति अपितु कर्तृवृत्ति प्राप्तिः इति बोधः जायते। सिद्धतया प्रकारीभूत कर्त्रोदकस्य अभेदेनैव अन्वयात् क्व व्यभिचारः इति वाच्यम्। अर्थात प्राप्त पदेन यस्तावत् इदानीम् अर्थः लब्धः कर्तृवृत्ति प्राप्तिः तत्र प्रकारीभूतः पदार्थः कर्तृपदार्थः तेन कर्त्रा उदक पदार्थस्य अभेदेन अन्वयात् क्व व्यभिचारः इति वाच्यम् इति प्रश्नः आसीत्। तदा उत्तरं यथा मया पूर्वं प्रतिपादितं नामजन्य प्रतीति विशेष्योरेव अन्वयः सच अभेदेनैव। अर्थात नामार्थयोर अभेद संसर्ग एव इति व्युत्पत्तौ अंशद्वयं वर्तते। प्रथमः अंशः नामजन्य प्रतीति विशेष्योरेव अन्वयः एकः अंशः। द्वितीयः अंशः वर्तते सच अन्वयः अभेदेनैव। इदानीं प्रश्नः भवति नामजन्य प्रतीति विशेष्योरेव अन्वयः इति कुतः लभ्यते? तदा उत्तरयति पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इति न्यायलब्धमिदम्। अर्थात पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इति लौकिक न्याय साहाय्येन अत्र प्रथमः अंशः लभ्यते यत् किं नामजन्य प्रतीति विशेष्योरेव अन्वयः न तु नामजन्य प्रतीति विशेष्य प्रकारयोः परस्परम अन्वयः। अतः इदानीम् उदक पदार्थः विशेष्यभूतः पदार्थः कर्तृपदार्थः तत्र नामजन्य प्रतीतौ प्रकारीभूतः तयोः परस्परम अन्वयः एव निषिद्धः। यदि अन्वयः एव नास्ति तर्हि अभेदान्वयः कुतः? यदि च विशेष्यभूतायां प्राप्तिक्रियायां उदक पदार्थस्य अन्वयः अंगीक्रियते तदा तु तत्र भेदान्वयस्य सत्वात् व्यपेक्षावादे अत्र व्युत्पत्ते व्यभिचारः स्यात्। अतएव वैयाकरणैः व्यपेक्षावादं तिरस्कृत्य कया तत्र केन वादेन समाधानं दत्तं तदा उच्यते एकार्थी भाववादेन। अर्थात समासे अस्माभिः एकार्थी भावः अंगीक्रियते अतः तत्र भिन्ना उपस्थितिरेव नास्ति व्युत्पत्ति विषयता नास्ति अतस्तत्र व्युत्पत्तेः व्यभिचारः वक्तुं न शक्यते इति समाधानम्। तदेव वदति नामजन्य प्रतीति विशेष्योरेव अन्वयः सच अभेदेनैव इति पदार्थः पदार्थेन इत्येतत् सिद्धो नियमः इति नामजन्य प्रतीति विशेष्ययोः तथा अन्वय नियमस्य व्यभिचार इत्याशयात्। यदा च अस्माभिः नामजन्य प्रतीति विशेष्ययोः अन्वयः अंगीक्रियते तदा प्रकृते एकं नाम उदकेति नाम द्वितीयं नाम प्राप्तेति नाम तत्र उभय नामजन्य प्रतीति विशेष्य भूतौ अर्थौ उदक प्राप्ति रूपौ अर्थौ तयोः परस्परम अभेदान्वयः न संभवति भेदान्वयः एव संभवति तथा सति व्यभिचारः वर्तते इत्यासेन व्यपेक्षावादे व्यभिचारः प्रदर्शितः एकार्थी भावम् अंगीकृत्य समाधानं दत्तम्। इदानीं सर्वैः श्रुतम् एकः अत्र विषयः भवद्भिः अवश्यम् अवगन्तव्यः।
यह विषयः अत्र टीकायां लिख्यते स विषयः सामान्येन अवगन्तुं शक्यते। यद्यपि विपेक्षावादे वैयाकरणैः व्युत्पत्तेः व्यभिचारः अवश्यं भवतीति प्रोक्तम्, किन्तु इदं कथनं दीक्षितमताभिप्रायेण प्राचां वैयाकरणानां मते अत्र व्युत्पत्तेः व्यभिचारः नव्यानां नागोजिभट्टवर्याणां यदि नव्यं मतम् अस्माभिः अङ्गीक्रियते तदा तु व्युत्पत्तेः व्यभिचारः नास्ति। अतएव कथं नास्ति? प्राचीनैः किमुच्यते? वृत्तिविग्रहयोः सर्वथा समानार्थकत्वं तैः नाङ्गीक्रियते। एवञ्च प्राप्तम् उदकम् यम् इति विग्रहवाक्यात् यदर्थकर्मक प्राप्तिकर्तृ उदकम् इति बोधः। विग्रहवाक्यात् उदक पदार्थस्य प्राधान्यं यदा वृत्तिः भवति वृत्तौ तावत् उदक पदार्थस्य विशेष्यत्वं नास्ति, प्राधान्यं नास्ति, तत्र अन्य पदार्थस्य प्राधान्यम्। एवञ्च वृत्तौ उदककर्तृक प्राप्तिकर्मेति बोधः प्राचीनैः वैयाकरणैः अङ्गीक्रियते। अर्थात् वृत्तिविग्रहयोः विशेष विशेषण भाव वैपरीत्येनापि तत्र वृत्तिः अङ्गीक्रियते प्राचीनैः भट्टोजी दीक्षित प्रभृतिभिः वैयाकरणैः। तन्मतानुसारेण अत्र वस्तुतः न्यायस्य व्यभिचारः वक्तुं शक्यते, किन्तु नागोजी भट्टस्य मतं यदा अङ्गीक्रियते तदा तु अत्र व्यभिचारो नास्ति। यतोहि प्राप्तम् उदकं यम् प्राप्तोदकः इति उभयत्रापि एकविधा एव शाब्दबोधः। तत्र लेशमात्रमपि विपरीतं यदि भवति तदा वृत्तिर्न जायते। विशेष विशेषण भाव वैपरीत्येन वृत्तिः नागेशेन नाङ्गीक्रियते। एवञ्च तन्मते तत्र प्राप्तम् उदकं यम् अथ च प्राप्तोदकः इति उभयत्रापि एकविधः शाब्दबोधः। कस्य बोधः उच्यते? इदानीं भवद्भिः टीकायां स्वयमेव पठितुमपि शक्यते। केवलं दिग्दर्शनमात्रम् अयं विषयस्तु अग्रे विस्तरेण अस्माभिः प्रोच्यते। कस्तावत् बोधः? तदा तत्र उच्यते प्राप्तम् उदकं यम्। अत्र बोधः भवति प्राप्ति कर्तृ अभिन्न उदक कर्म इति बोधः। कः बोधः? प्राप्ति कर्तृ अभिन्नम यद उदकम तत्कर्म, अर्थात प्राप्त कर्तृ अभिन्नोदक कर्म इति बोधः विग्रहवाक्यात्। समासेनापि समासादपि अयमेव बोधः। कः बोधः? प्राप्ति कर्तृ अभिन्नोदक कर्म इति बोधः। एवञ्च अस्मिन् बोधे अङ्गीक्रियमाणे पश्यतु तत्र प्राप्त पदस्य प्राप्तिकर्ता अर्थः, उदक इत्यस्य उदक पदार्थः। तत्र प्राप्त पदस्य यः प्राप्तिकर्ता अर्थः तस्य प्राप्तिकर्तुः अभेद संबंधेन उदक पदार्थे अन्वयः। विशिष्टस्य पुनः तत्र कर्मतया अन्य पदार्थे अन्वयः। एवञ्च प्राप्तिकर्तृ अभिन्नम यदुदकम तत्कर्म ग्रामः। एवं बोधः उभयत्रापि अङ्गीक्रियते नागेश मते। तदा तु द्वयोः नामार्थयोः विपेक्षावादेपि अत्र अभेदान्वयः एव। अतः अत्र व्युत्पत्तेः व्यभिचारः नास्ति विपेक्षावादेपि। नव्यानां मते व्यभिचारः यः प्रदर्शितः स च व्यभिचारः प्राचां दीक्षितानां मते। तर्हि अत्र शंका भवति भो तदेव उच्यते तदेव ब्रुवाणः इदानीम् अहम् अग्रे सरामि। तर्हि अयं प्रश्नः भवति भो तत्र कर्मतायाः निरूपिका क्रिया भवति, उदक निरूपितं कर्मत्वं कथम्? अयं प्रश्नः आगच्छति।
यतो हि कर्मादिकारकाणां तत्र निरूपिका अर्थात कर्मत्व निरूपिका क्रिया भवति न तु नामार्थः उदकादि पदार्थः। तर्हि कथम इदानीम् उच्यते प्राप्तिकर्तृ भिन्नं यदुदकं तन्निरूपितं कर्मत्वं वर्ण्यते भवता तत्तु न संगच्छते। तदा एकः न्यायः वर्तते बैथी महोदयाः, तत्र न्यायः वर्तते सविशेषणे विधि निषेधौ विशेषे बाधे सति विशेषणम उपसंक्रामतः। अर्थात विशेषण विशिष्टे विधि निषेधौ अस्तः किंतु तौ विधि निषेधौ विशेष्ये बाधितौ वर्तेते तदा कुत्र उपसंक्रामतः विशेषणांशे। पश्यतु इदानीं प्राप्ति विशिष्टः यः उदक पदार्थः तन्निरूपितं कर्मत्वम् उच्यते। तत्र विशेष्यांशः वर्तते उदक पदार्थः। तत्र तस्मिन् उदक पदार्थे कर्मता निरूपकत्वं न संभवति। संभवति किम? न संभवति। अतः कुत्र गच्छति तन्निरूपकत्वम्? इदानीं विशेषणांशे। अर्थात उदक पदार्थे यह विशेषणीभूतः पदार्थः प्राप्ति पदार्थः प्राप्ति क्रिया तत्र कर्मता निरूपकत्वम् इदानीं प्रतीयते। किंतु शाब्दबोधे तु तथा नास्ति। शाब्दबोधे तु कर्मता निरूपकत्वं कुत्र प्रतीयते? उदके एव। कथं प्रतीतिः स्यात् इति प्रश्नः। तदा उच्यते तत्र कर्मता निरूपकत्वं यत् प्राप्ति क्रियायां वर्तते तन्निरूपकत्वम् इदानीम् उदके आरोप्यते। अवगतम्? अर्थात कर्मता निरूपकत्वं यद विशेषणांशे प्राप्ति क्रियायां तन्निरूपकत्वं विशेष्यांशे उदके आरोप्यते। एवंच तादृशः शाब्दबोधः वर्णयितुं शक्यते। अर्थात उदक पदार्थे आरोपितं कर्मता निरूपकत्वम् आदाय शाब्दबोधः अस्माभिः करणीयः। एवंच तत्र बहुधा न्यायः तत्र अन्येन अन्येन प्रकारेण उच्यते, किन्तु मया यथा उक्तं लिखतु एकवारं। तत्र सविशेषणे विधि निषेधौ विशेष्ये बाधे सति विशेषणम उपसंक्रामतः। अर्थात विशेषण विशिष्टे विधि निषेधौ उक्तौ तत्र विशेष्यांशे यदि बाधः अस्ति तयोः तदा उभौ द्वौ अपि विशेषणांशे उपसंक्रामतः। क्वचिदेवमपि उक्तं वर्तते तत्र सविशेषणे बाधिता बुद्धिः विशेषणांशे उपसंक्रामति। एवमपि न्यायशास्त्रे क्वचिदस्ति तस्य स्वरूपं। यथा एकः दृष्टान्तः दीयते स्वर्गी ध्वस्तः, क्वचित् स्वर्गी ध्वस्तः इति, क्वचित् शिखी ध्वस्तः इति। तत्र पुण्याद्यर्जनेन स्वर्गं कश्चन प्राप्तवान्, अतः स्वर्गः अस्य अस्ति इति स्वर्गी आत्मा कश्चन वर्तते। इदानीं भवद्भिः ज्ञायते एव क्षीणे पुण्ये मर्त्यलोके विसन्ति। तस्य पुण्यं यदा समाप्तं तदा स्वर्गः सुखविशेषः समाप्तः। तर्हि कः नष्टः इदानीं? पुण्यक्षये कस्य नाशः संजातः? स्वर्गस्य नाशः, न तु स्वर्गिणः आत्मनः नाशः। तस्य नाशः नास्ति। किन्तु किम् उक्तम् अस्माभिः? स्वर्गी ध्वस्तः। तर्हि ध्वंस प्रतियोगित्वं तत्र स्वर्गिणी इदानीं बाधितम्। अतः इदानीं ध्वंस प्रतियोगित्वं कुत्र प्रतीयते? विशेषणीभूते स्वर्गे। तथैव कश्चन शिखा विशिष्टः वर्तते शिखी। अनन्तरं शिखायाः ध्वंसः संजातः, शिखायाः छेदनं संजातं, तदा किमुच्यते? शिखी ध्वस्तः। इदानीं शिखी न ध्वस्तः, शिखा एव ध्वस्ता। ध्वंस प्रतियोगित्वं तत्र शिखायामेव वर्तते, विशिष्टे नास्ति। अतः विशिष्टे बाधिता बुद्धि विशेषणम् उपसंक्रामति। यथा तथैव प्राप्ति कर्तृ अभिन्न उदक कर्म इत्यत्रापि कर्म निरूपकत्वं यद उदके बाधितं तन्निरूपकत्वं कुत्र प्रतीयते? तत्र उदक पदार्थे
विशेषणीभूते प्राप्ति पदार्थे। एवं तत्र भैरवी टीकायां कश्चन संक्षेपतः विचारः कृतः वर्तते। आहत्य किमायातं व्यपेक्षावादे यदि व्यपेक्षावादम् अंगीकृत्य वृत्ति अस्माभिः अंगीक्रियते तदा व्युत्पत्तेः व्यभिचारः अस्ति, किंतु दीक्षित मते व्यभिचारः, किंतु नागेश मते समासे व्यपेक्षावादांगीकारेपि नामार्थयोर अभेद संसर्ग एवेति व्युत्पत्तेः व्यभिचारो नास्ति। अतः व्यभिचार कथनं तत्समाधानं प्राचां मताभिप्रायेण इति टीकाकर्तॄणाम् अत्र अभिप्रायः प्रतीयते। अस्तु, इदानीं मूलं पठामः पुनः तत्र व्यभिचारः कथमस्ति एकं समाधानं दत्तं। किं तुष्यतु दुर्जन न्यायेन, अर्थात् यथा पचति इत्यत्र प्रत्यार्थ प्राधान्यस्य त्यागः तथा प्राप्त पदादि विषयेपि प्रत्यार्थ प्राधान्यस्य यः त्यागः तेन कृतः तम त्यागम अंगीकृत्य एकार्थी भाववादिना समाधानं दत्तं। पदार्थः पदार्थेन अन्वेति न तु पदार्थैक देशेन इति न्यायम् अंगीकृत्य। इदानीं वस्तुतः वदति भो, पचति इत्यत्र यथा प्रत्यार्थ प्राधान्यस्य त्यागः अस्माभिः क्रियते तथा प्रत्यार्थ प्राधान्यस्य त्यागः प्राप्त पदादि विषये कृदन्तस्थले कर्तुमेव न शक्यते। पूर्वं तु कर्तुं शक्यते इति अंगीकृत्यापि समाधानं विहितम्। इदानीम् उच्यते पचति गच्छति पठति इत्यादिषु तिङन्तस्थलेषु प्रत्यार्थ प्राधान्यस्य त्यागेपि प्राप्त पदादि विषये प्रत्यार्थ प्राधान्यस्य त्यागः कर्तुमेव न शक्यते। कुतः? अत्र विषयः महान् वर्तते। मम तु बहु अत्र जिज्ञासा भवति, तत्समाधाना अन्वेषणेपि मम जिज्ञासा वर्तते, किन्तु पूर्वं ग्रन्थे किं लिखितं तदहं वदामि। तत्र वदति कृत प्रत्ययस्थले तिङ् प्रत्ययस्थले कश्चन भेदः वर्तते। पचति इत्यत्र यथा पंचकं प्रातिपदिकार्थ इति पक्षः प्रातिपदिकार्थ विषये भवद्भिः श्रुतः वर्तते, अंगीकृतः वर्तते, तथैव धातु विषयेपि पंचकं धात्वर्थः इति पक्षः अंगीक्रियते। अर्थात् पचति इत्यत्र ति प्रत्ययस्य यस्तावत् कर्ता अर्थः उच्यते, वस्तुतः ति प्रत्ययस्य कर्ता वाच्यार्थः नास्ति। अथ च या एकत्व संख्या उच्यते सापि एकत्व संख्या ति प्रत्यय वाच्या नास्ति। तथैव वर्तमान कालः तिङ् प्रत्यय वाच्यो नास्ति। किमागतं? ति प्रत्ययस्य ये त्रयः अर्थाः वाच्याः अस्माभिः ज्ञायन्ते, वस्तुतः ति प्रत्ययस्य ते वाच्यार्थाः न सन्ति। अपितु यथा पच धातुः गम धातु फलव्यापारौ द्वौ अर्थौ ब्रूते, तथैव धातुः एतद् अर्थत्रयमपि ब्रूते। एवञ्च पञ्चापि अर्थाः, अर्थात् तत्र फलं, व्यापारः, कर्ता, संख्या, कालः, इमे सर्वेपि अर्थाः तत्र धातोरेव सन्ति। तिङादि प्रत्ययाः द्योतकाः। यथा अजा इत्यत्र अस्माभिः स्त्रीत्व विशिष्टा अजा इत्यर्थस्य प्रतीतिः क्रियते। अजाम आने इत्यत्र स्त्रीत्व विशिष्टाम अजाम आने इत्यर्थस्य प्रतीतिः। तत्र अज प्रातिपदिकस्य यथा अजे अजत्वे शक्तिः वर्तते, तथैव स्त्रीत्वे अर्थेपि अज प्रातिपदिकस्यैव शक्तिः। अर्थात् अज प्रातिपदिक वाच्यं स्त्रीत्वं, द्योतकस्तावत् तावादि प्रत्ययः। अतएव
स्त्रियाम् इत्यस्य स्त्रीत्वे द्योत्येटावादयः इत्यर्थाः भाष्यादौ कौमुद्यां च वर्णिताः सन्ति। तत्र एकः नियमः वर्तते, यः प्रत्यार्थः द्योत्यार्थः भवति सः सर्वदा विशेषणतया भासते। यस्तावतर्थः वाच्यार्थः प्रत्ययवाच्यार्थः भवति, प्रत्ययस्य वाच्यार्थः भवति, तत्र प्रत्ययवाच्यार्थः प्रत्यार्थः विशेष्यतया भासते। अतएव अजाम आने इत्यत्र ताप प्रत्ययेन द्योत्यम यदि स्त्रीत्वं तत् प्रत्यार्थः अथापि विशेषणतया भासते। अतएव स्त्रीत्व विशिष्ट विशिष्टाम अजाम आनय इत्यादि बोधः आनयनादि क्रिया अपि तत्र संभवति। यदि अत्र स्त्रीत्वस्य वाच्यत्वम् अंगीक्रियते तदा प्रत्यार्थत्वात् स्त्रीत्वस्य प्राधान्यं स्यात्। प्राधान्ये सति तत्र अजनिष्ठं स्त्रीत्वम् आनयति बोधः स्यात्, तच्च न संभवति। अजनिष्ठं यदि स्त्रीत्वं तद आनेतुं न शक्यते इति कृत्वा अत्र बोधः एव न स्यात्। अतः यत्र प्रत्यार्थस्य विशेषणत्वं वक्तव्यं तत्र प्रत्यार्थस्य द्योत्यत्वम् अस्माभिः अंगीक्रियते। तथैव प्रकृते पचति गच्छति पठति इत्यादिषु तत्र कर्ता कर्म कालादयः कर्तृकर्म कालादयः इमे सर्वेपि तिङ् प्रत्यय द्योत्याः न तु वाच्याः। अतएव एतेषाम् अर्थानां विशेषणत्वं प्रकृत्यर्थं प्रति जायते, यथा अजा इत्यत्र विशेषणत्वं स्त्रीत्वस्य। किन्तु पाचकः पाठकः इत्यादिषु स्थलेषु तत्र कृतप्रत्ययानां वाचकत्वमेव अंगीक्रियते। तत्र कर्ता कर्म इत्यादयः ये अर्थाः सन्ति ते सर्वेपि अर्थाः पाचकादि स्थले तत्र प्रत्ययवाच्याः। अतः यत्र कर्ता प्रत्यार्थः प्रत्ययवाच्यार्थः तत्र तु कर्तुः कर्मणः वा प्रत्यार्थस्य विशेष्यत्वमेव भवति, न तु विशेषणत्वम्। एवञ्च प्राप्त पदे तप्रत्ययः कर्तरि वर्तते, सच कर्ता वाच्यः न तु पचति इत्यत्रैव प्रत्ययद्योत्यः। एवञ्च तत्र कर्तुः तप्रत्ययवाच्यत्वात् प्राधान्यमेव न तु विशेषणत्वं। पचति इत्यत्र तु तिङ् प्रत्ययस्य द्योतकत्वात् तत्र कर्तुः द्योत्यत्वेन विशेषणत्वम् इति सिद्धान्तः कश्चन वैयाकरणैः अंगीक्रियते। अतएव प्राप्त पदादि विषये प्रत्यार्थ प्राधान्यस्य त्यागः कर्तुमेव न शक्यते। यदि प्रत्यार्थ प्राधान्यस्य त्यागः नास्ति तदा तु तत्र दूषणं यथा भवता वारितं तथा वारणं कर्तुं न शक्यते इति अत्र अभिप्रायः। किन्तु अत्र भवतां समेषां कृते एका चिन्तना वर्तते। भवन्तः पश्यन्तु, अत्र पचति इत्यत्र सैव धातुः पंचसु अर्थेषु सक्तः। तत्र पंच अर्थान् धातुः एव प्रकटयति उपस्थापयति। पाचकः इत्यत्र सधातुः कर्तारं नोपस्थापयति इत्यत्र किं विनिगमकम्? अत्र मूले विनिगमना किंचित् प्रमाणं वा नैव दत्तं। यद्यपि टीकायां लाघवं गौरवं किंचित् चर्चितं, भैरवीकारः वदति पचति इत्यत्र पंचसु अर्थेषु पच धातोः यदि शक्ति अंगीक्रियते तर्हि सक्तः धातुः भवति, सक्तता धातौ भवति, सक्ततावच्छेदकं पच धातुत्वम् एकम्। यदि प्रत्ययानां तेषु तेषु अर्थेषु शक्तिः अंगीक्रियते तदा सक्तता तत्तत् प्रत्ययेषु भवति। सक्ततावच्छेदिका नाना अनुपूर्वी जायते, अतः लाघवात् पंचसु अर्थेषु धातोरेव शक्तिः कल्पनीया इति भैरव मिश्रः टीकायां वदति। किन्तु भो सायव स्थितिः कृदन्तस्थलेपि तत्रापि यदि धातूनामेव पंचसु अर्थेषु शक्तिः अंगीक्रियते
तदा तत्रापि सक्ततावच्छेदके लाघवम् अतः किं विनिगमकमिति चेत् तदा उच्यते तत्र कारणमस्ति। तिङन्तस्थले भावप्रधानम् आख्यातं सत्त्वप्रधानानि नामानि एवं विधानि नानावचनानि भाष्यादिषु अपि समुपलभ्यन्ते। क्रियाप्रधानम् आख्यातं पचति भवति इत्यादयः नैके प्रयोगाः भाष्ये तत्र दृष्टिपथम् आयान्ति। अतः तत्तद् वचनैः अस्माभिः अत्र किं क्रियते, प्रत्यार्थस्य प्राधान्यं नाङ्गीक्रियते, अपितु धात्वर्थस्य क्रियायाः प्राधान्यं वक्तव्यम्। अतः तत्तद् वचनप्रामाण्यात् तिङादीनां द्योतकत्वम्। किन्तु कृद्विषये तु पाचकः देवदत्तः इत्यादौ सामानाधिकरण्यानुरोधेन प्रकृतिप्रत्ययौ सहार्थं ब्रूतः तत्र प्रत्यार्थस्य प्राधान्यम् इति सामान्यवचनेन तद्विरुद्धस्य वचनस्य कृद्विषये असत्वात् अस्माभिः प्रत्ययानां वाचकत्वमेव अस्माभिः अङ्गीक्रियते। यतोहि तत्तच्छास्त्राणि तत्र प्रमाणभूतानि सन्ति। कर्तरि कृत् तयोरेव कृत्यक्तखलर्थाः इत्यादीनि सूत्राणि तत्र प्रमाणभूतानि सन्ति। यद्यपि लह कर्मणि च भावे चाकर्मकेभ्यः इत्यादीनि सूत्राणि अत्रापि सन्ति। एवञ्च अत्र तत्र तिङ् प्रत्ययस्थले द्योतकत्वाङ्गीकारे तत्र वचनानि सन्ति। यद्यपि तत्रापि अर्थबोधकानि वचनानि सन्ति लह कर्मणि च भावे इत्यादीनि, किन्तु भावप्रधानम् आख्यातं सत्त्वप्रधानानि नामानि क्रियाप्रधानम् आख्यातम् इत्यादीनि बहूनि तत्र वचनानि समुपलभ्यन्ते। अतः तिङां द्योतकत्वं कृद्विषये तु तथा वचनं नास्ति इति कृत्वा प्रत्ययानां वाचकत्वम् अङ्गीकृत्य तत्र प्रत्ययार्थस्य प्राधान्यम् अङ्गीक्रियते। अतः यदुक्तं विपेक्षावादिना तिङन्तस्थले यथा प्रत्यार्थ प्राधान्यस्य त्यागः तथा प्राप्त पदादि विषयेपि प्रत्यार्थ प्राधान्यस्य त्यागः तन्न युक्तम्। कुतः तिङ् विषये अस्माभिः द्योतकत्वम् अङ्गीक्रियते, कृद् विषये अस्माभिः द्योतकत्वं नाङ्गीक्रियते। अद्य भवतां सर्वेषां सौभाग्यम्, अस्माकं गुरुचरणाः साक्षादत्र आगच्छन्ति पञ्चानां निमेषाणां कृते। पुनः पद्मनाभ महोदयानां भाषणम्। इदानीं शुक्लमहोदयाः तत्र उपस्थिताः सन्ति, अस्माकं गुरुवर्याः, येषां चरणसन्निधौ सर्वादौ काश्याम् अस्माभिः व्याकरणम् अधीतं, विशिष्य कारकप्रकरणं तेषां चरणसन्निधौ अधीतं। ते इदानीं सन्ति, अतः तान् अहम् आह्वयामि।